नमः अथ द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ताये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मया वेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे युक्ततमामनः एतच्छरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिभ्यं च कूटस्थमचलं गृहम् संयमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतैः देवताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हीनतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्तरः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि अचिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आर्द्रस्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन मामिच्छाप्तुं धनञ्जय अभ्यासे समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन्नवाप्नसि अथैतदशक्तोषि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं तत कुरु यदात्मा श्रेयो विज्ञानमभ्यास कर्मफलत्यागत्यागशान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रकर्म एव च निर्ममोहिरहङ्कार समदुःखसुलक्ष्मि सन्तुष्ट सततं योगी यदात्मा दृढनिश्चयः मय्यर्पितमनोभूति योगतर्कसमेव्ययः यस्मान्नोद्विजते लोक लोकान्नोद्विजते च यः हर्षामर्षभयोद्वेगैभूतो यसमे प्रियः अनवेक्ष शुचिर्दक्ष उदासीनो गतव्यजः सर्वारम्भपरित्यागी यो मद्भक्तसमे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यसमे प्रियः समशत्रौ च मित्रे च तथामानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिद्रातुर्मौनि सन्तुष्टो येन केनचित् अनि एतस्थिरमये भक्तिमान्ये प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धानामत्परमाः ॐ नस्त इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः।